अस्तु, कोऽपि पठिष्यति किम्? कोऽपि पठिष्यति? अस्माभिः अहं सम्बन्धः वदामि वा? समाप्ताः। अहं वदामि। वदतु। या कुन्देनु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमा आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदाम् जाड्यान्धकारापहाम् हस्ते स्फटिकबालिकां विदधतीं। स्फटिक नास्ति भगिनी, पुनः एकवारम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। नमो नमः। नमो नमः। अस्माभिः तद्धितानाम् अभ्यासः कृतः खलु? तर्हि स्फटिकस्य इयं स्फाटिका इति, स्फाटिकामाला। अस्तु, सर्वेषाम् अस्यां कक्षायां स्वागतम्। अद्य वयं शत्र प्रत्ययं वयं पठिष्यामः। तस्य किञ्चित् विषयज्ञानं दातुम् इच्छुकः अस्मि। यथा भवन्तः सर्वे द्रष्टुं शक्नुवन्ति, अस्माभिः पूर्वम् अपि पठितं, धातुभ्यः त्रयः प्रत्ययाः विद्यन्ते। कृत् प्रत्ययः, तिङ् प्रत्ययः, विकर्ण प्रत्ययः। एते धातुभ्यः विधीयन्ते। एतेषु तिङ् प्रत्ययः तथा विकर्ण प्रत्ययः लकाराणां रूपाणि निर्मापयति। पुनः कृत् प्रत्ययः यदा धातुभ्यः युज्यते चेत् तेषां प्रातिपदिकस्य निर्माणं भवति, नामपदस्य निर्माणं भवति। यथा वयं पठ इति धातुना सह यदा वयं लकाररूपं पश्यामः, पठ धातुना सह यद् तिङन्तं रूपं पश्यामः चेत् पठ अधिकं शप् अधिकं तिप् प्रथम पुरुष एकवचनस्य प्रत्ययः, तथा पठति इति रूपं सिद्ध्यति। पुनः तत् शप् प्रत्ययः इति विकर्ण प्रत्ययः अत्र अस्ति, गणविकर्ण इति कथ्यते। पुनः यथा वयं पश्यामः लृट् लकारे स्य इति प्रत्यय वयं प्राप्नुमः, पठिष्यति, गमिष्यति। एते स्य अत्र प्रत्ययः अस्ति चेत् लकार प्रत्ययः इति नाम्ना ज्ञायन्ते। So there are two types of vikarana pratyayas. One is called gana vikarana pratyaya and second is called lakara vikarana pratyaya. Similarly, when we are doing lut pratyaya,
will have a tas as a pratyaya, right? Bhavita, bhavitarau, bhavitarah. एते रूपाणि वयं प्राप्नुमः। पुनश्च कृदन्तानां कृते वयं वक्तुं शक्नुमः यत् षित् इति प्रत्ययाः सन्ति, यथा शत्र शानच् प्रत्ययाः। अस्मिन् शकारस्य इति संज्ञा क्रियते, तालव्य शकारस्य इति संज्ञा क्रियते। अतः एते प्रत्ययाः षित् प्रत्ययाः कथयन्ते। षित् प्रत्ययाः सार्वधातुक प्रत्ययाः भवन्ति। अनन्तरं अन्यापि कृदन्त प्रत्ययानां विषये वयं जानीमः, यथा अथवा तुमुन् ल्यप् एते सर्वे कृत प्रत्ययाः भवन्ति। यथा कृत प्रत्ययाः धातुभिः सह विधीयन्ते, एतेषां योजनेन नूतनस्य प्रातिपदिकस्य निर्माणं भवति। यथा क्तवतु शत्रु शानच्, यथा वयं पठिष्यामः। यदा क्त प्रत्यय क्तवतु प्रत्यय वयं स्वीकुर्मः, गम् अधिकं तवतु, तर्हि तवतु इति प्रत्ययस्मात् क्त ककारस्य इति संज्ञा भवति, उकारस्य इति संज्ञा भवति, तवत् इति अवशिष्यते। तर्हि रुकं कथं भवति? गतवत् इति प्रातिपदिकं सिद्ध्यति। प्रथमा विभक्तौ गतवान्, गतवन्तौ, गतवन्तः इति रूपाणि वयं प्राप्नुमः। तद्वदेव शत्रुप्रत्ययः यत् वयं पठिष्यामः अद्य, तत्र समानमेव भवन्ति। अत्र कानिचन उदाहरणानि वयं पश्यामः। शत्रुप्रत्ययस्य प्रयोगः कुत्र वर्तते? बालकः पठन् निद्रां कृतवान्। एकनिमिषं, टङ्कणदोषः क्रियम्। पठन् निद्रां कृतवान्। अशोकः गच्छन् धेनुं दृष्टवान्। लेखकः लिखन् एव गानं शृणोति। भक्तः देवं ध्यायन् प्रदक्षिणं कृतवान्। सः संगीतं शृण्वन् दुःखं विस्मरति। अत्र वयं किं द्रष्टुं शक्नुमः? क्रियाद्वयं भवति, समानसमये क्रियाद्वयं भवति। यथा वयं पूर्वं पठितं तवतु प्रत्यये वा त्वा प्रत्यये क्रियाद्वयं भवति, परन्तु एकस्याः क्रियायाः समापनं यदा भवति, अनन्तरं क्रियायाः आरम्भं भवति। अस्तु, परन्तु अस्मिन् प्रत्यये किं भवति? द्वे क्रिया समानमेव समये भवति। अत्र बालकः पठति, बालकः निद्रां करोति, समानमेव समये भवति। यथा वयं वदामः, इदानीं सर्वेषु गृहेषु एवं भवति, यत् सर्वे जनाः वयं चलचित्रं पश्यामः वा टेलिविजन् पश्यामः, खादनं भोजनं कुर्मः, सर्वेषु गृहेषु इति विद्यमानः अस्ति। मम गृहे अपि अस्ति, अहमपि करोमि, तादृशमेव करोमि। परन्तु क्रियाद्वयम् एकस्मिन्नेव काले भवति। अहं दूरवाणीं पश्यामि, मोबाइल लैपटॉप मध्ये लैपटॉप पश्यामि वा दूरदर्शनं पश्यामि, तस्मिन् समये अहं भोजनमपि करोमि। तर्हि क्रियाद्वयं समानसमये भवति। So there has to be two kriyas happening at the same time, and the most important, the karta has to be the one. Karta has to be the one. So balakah pathati saiva nidram karoti. अतः बालकः पठन् निद्रां कृतवान्। अशोकः गच्छति धेनुमपि पश्यति, गच्छन्
धेनुं दृष्टवान्। लेखकः लिखति। तस्मिन् समये एव सः गानं शृणोति अथवा गीतं शृणोति। अतः अस्मिन् वाक्येऽपि शत्रुप्रत्ययस्य प्रयोगः विद्यते। भक्तः प्रदक्षिणं करोति। तस्मिन् समये एव देवस्य ध्यानं करोति। अतः शत्रुप्रत्यय अत्र योजितः। सः संगीतं शृण्वन् दुःखं विस्मरति। सः यदा दुःखं प्राप्नोति सः संगीतं शृणोति। अतः संगीतं शृण्वन् दुःखं सः विस्मरति। अवगच्छति वा? अयम् अस्य प्रयोगः कुत्र वर्तते? प्रथमं वर्तमानकाले भवति। क्रिया वर्तमानकाले यह भवन्तः सर्वे जानन्ति क्रियायाः मनीषा आरम्भं दादा न गलका से आपके हमने बरोबर क्रिया वर्तमानकाले भवति। कंटिन्यूअस क्रियायाः आरम्भं पूर्वं जातम्। इदानीं क्रियायाः समाप्ति न भवति। अतः क्रियाः प्रचलति। अतः वयं तस्मिन् समये अस्य प्रयोगः कर्तुं शक्नुमः। अस्तु, वर्तमानकालिकः प्रत्ययः अयम्। कर्ता बोधयति। अत्र बालकः पठन् गच्छति। अतः पठन् इति शब्दः बालकस्य विशेषण भवति। अतः बालकः पठन् अस्ति। अत्र कः पठन् अस्ति? बालकः पठन् अस्ति। अत्र बालकस्य विशेषण रूपेण अस्य प्रत्ययः से प्रयोगः वर्तते। एतावत्पर्यन्तं सर्व अवगन्तुं शक्नुवन्ति वा? आम्। कापि शङ्का नास्ति? अस्तु, परस्मै धातुभ्यः शत्रुप्रत्यय विधीयते। वयं वक्तुं शक्नुमः ये धातवः परस्मैपदी प्रत्ययाः प्राप्नुवन्ति तेभ्यः धातुभ्यः अयं प्रत्ययः विधीयते। यथा सर्वदा वयं जानीमः, धातुपाठं वयं स्वीकुर्मः चेत् वयं ज्ञातुं शक्नुमः। परन्तु विशिष्टेषु परिस्थितिषु कोऽपि लकारः कोऽपि धातुः परस्मैपदी अपि प्रत्ययः प्राप्नोति। यथा रम धातु अस्ति, सामान्यरूपेण वयं आत्मनेपदी प्रत्ययस्य योजनं कुर्मः। परन्तु वि उपसर्गेण सह तः वीरमति इति परस्मैपदी रूपं प्राप्नोति। अतः तस्मिन् समये अपि विरमन् इति वयं वक्तुं शक्नुमः। अत्र साधारणरूपेण वयं पश्यामश्चेत् परस्मैपदी ये धातवः सन्ति तेभ्यः प्रत्ययस्य विधानं भवति। आत्मनेपदी धातुभ्यः शानच् इति नाम्ना प्रत्ययस्य विधानं भवति। अस्य पठनं वयम् अग्रिमे स्तरे करिष्यामः। शत्रु प्रत्यये शकारस्य ऋकारस्य लोपः भवति। इत् संज्ञा इति नाम्ना काचित् संज्ञा अस्ति पाणिनिव्याकरणे। तस्मात् अत्र लोपः भवति। शकारस्य ऋकारस्य च अत् इति अवशिष्यते। तर्हि पठ धातुना सह वयम् अत् इति योजयामः चेत् पठत् इति प्रातिपदिकस्य निर्माणं भवति। पठत्। वद् धातुना सह अत् इति योजयामः चेत् वदत् इति प्रातिपदिकस्य निर्माणं भवति। इदानीं पश्यन्तु, ये प्रातिपदिकानि सन्ति तेषां सर्वेषु लिङ्गेषु उपयोगः भवति। पुल्लिङ्गे अपि भवति, स्त्रीलिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति। अत्र तकारान्तप्रातिपदिकं भवति। यथा पठत् अस्ति चेत् निश्चयेन तकारान्त अस्ति। अतः तकारान्तप्रातिपदिकं सर्वत्र भवति। इदानीं रूपाणि
कथ्यं भवति तेषाम् अभ्यासं लघु अभ्यासं वयं कुर्मः। कोऽपि वक्तुम् इच्छति वा? हस्तम् उन्नयतु कृपया। किं वदामि? आह्वयामि वा? पठति इति शत्रुप्रत्ययन्तस्य शत्रुप्रत्ययरूपं किं भवति? पठन्। पठन्। उत्तमं। भुवनेश्वरी, अत्र इति प्रातिपदिकं वक्तव्यं, न तु पुल्लिङ्गशब्दः। प्रातिपदिकं पठत्। उत्तमं, पठत्। इदानीं लिखति, लिखति, वदतु। लिखन्। लिखत् इति प्रातिपदिकं भवति। लिखत्। तिष्ठति। अहम् आह्वयामि वा? दक्षा भगिनी वदतु। तिष्ठति। किं? तिष्ठत्। उत्तमं। सुजाता महोदय, नृत्यति। नृत्यन्। हा, तकारान्त अस्ति। नृत्यत्। परन्तु शत्रुप्रत्यय नृत्यन् न। न, अत्र किं मया उक्तं? प्रातिपदिकं वक्तव्यम्। आम्, नृत्यत्। पठन् अस्ति, गच्छन् अस्ति, सर्वे पुल्लिङ्गशब्दाः भवन्ति। अस्तु। नृत्यत्। कथयति। सीमा भगिनी वदतु। अन्म्यूट् भवन्तु। कथयत्। कथयत्। उत्तमं। संपत् कुमार महोदय, अस्ति। अस्थ महोदय। न, अस् धातु अस्ति, अस्य शत्रुप्रत्ययान्तरूपं किम्? भू भवति। हा, अन्य कोऽपि मा वदतु, सः प्रयासं करोति, सः वदतु भवान्। असन् महोदय। न, अन्य कोऽपि? भवत् महोदय। अस्ति। अस्ति। भवत् कुत्र आगच्छति? अस्ति इति पदमस्ति। अस् धातोः शत्रान्तरूपं किं भवति? आसन्। स्था भवति महोदय। तत्। सत्। सत्। करोति। दीपक महोदय, वक्तुं शक्नोति वा? वदतु। सत्। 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 सत् सत्। सत्। सत् सप्तम्याः प्रयोगः वयं कुर्मः खलु? सति सप्तमी एव। करोति। रीटा भगिनी? कुर्वन्। कुर्वन्, कुर्वत्। कुर्वत्। भुवनेश्वरी भगिनी, छिनत्ति। छिनत्। छिनत्। छिन्दत् इति भवति। छिन्दत्। छिन्दन्, छिन्दत्। छिन्दत्। अस्तु। ब्रवीति। ब्रवीति। ब्रूय् धातु। दीपक महोदय, ब्रवीति। ब्रुवत्। ब्रुवत्। उत्तमं। हन्ति। हन् धातु। प्रेरणा भगिनी वदति वा? हनन्त्। न, भगिनी जानाति। हन् धातोः रूपाणि कथं भवति? लट् लकारे वदतु। अस्तु, वक्ष्यामि। घ्नत। घ्नत्। घ्नत इति सिद्ध्यति। अस्तु, पश्यन्तु अत्र कोऽपि पठन्तु। सुहास् महोदय, कृपया पठतु। पठतु। पठति, अत्र पठति अथवा पठन्। अस्ति सन्। लिखति लिखन्। करोति कुर्वन्।
हाँ, धन्यवादः भवता। इदानीं शोभा महोदय वदतु। तिष्ठति तिष्ठन् हम्म। छिन्नति छिन्दन् छिन्नति नृत्यति नास्ति, छिनत्ति sorry, छिनत्ति। छिनत्ति छिन्दन् हम्म। नृत्यति नृत्यन् ब्रवीति ब्रुवन् हम्म। कथयति कथयन् हन्ति घ्नन् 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 अथवा प्रातिपदिकं घ्नत्। इदानीं रूपाणि कथं ज्ञातव्यानि इति अहं पाठयामि। अत्र पश्यन्तु, लटि अत्र अस्ति। एकवारम् अत्र पश्यतु, लट् लोपये बहुवचने रूपं कथं भवति। अत्र पठ धातु बहुवचने अस्ति, पठन्ति। पठन्ति तस्मात् अन्ति इति वयं निष्कासयामः, तर्हि पठत् इति तिष्ठति। So the last inti we will remove, so the pathat iti rupam sthiyate. Tadrishameva likhanti, likhat, we will remove anti, the last anti from the likhanti. So likhat will be get the pratipadikam. Actually we will state likhan will be in the prathama vibhakti of pulling shabda. This is an easier way of knowing the thing, but now we are practicing the pratipadikam. So just keep this in mind. So out of likhanti, we just remove the ti and likhan will be there. So likhan will be pulling shabda prathama vibhakti, right? But we have to get the pratipadikam. So I am giving you likhat. Okay. Nrityanti, we are removing the an, so nrityat. Chorayanti, we are removing anti, chorayat. So actually when we are removing ti, generally what they say, just remove the ti and the chorayan will be there. But we are practicing the pratipadik. Kurvanti, kurvat. Kshipanti, kshipat. Santi, sat. So we are removing an, nakara and ikara. Ghnanti, hanti, ghnataha, ghnanti. Gnat iti pratipadikam. Dadati, dadat. Bhavanti, bhavat. Krinanti, krinat. Bruvanti, bruvat, bruvat. हम प्रेषयिष्यामि अनि भगिनी, इदानीं लेखनं मास्तु, अहं प्रेषयिष्यामि, चिन्ता मास्तु। इदानीं शृणोतु, ध्यानेन पश्यन्तु। अवगच्छन्ति वा सर्वे? हाँ, just read. Someone can please try. ये प्रातिपदिक रूप है, प्रातिपदिक, हाँ, ये प्रातिपदिकं रूपाणि सन्ति अत्र। समान किं भवति, वयं यदा वयं पठामः तर्हि सर्वे वदन्ति यत् नकार इकारस्य लोपः करणीयः. So when we are doing a lopah of nakara and ikara, then pathat iti tishyati. Pathat, likhat, nrutyat, sarvatra. So, and when we are in the beginning stage, we are just saying pathan. So we are just removing the takara and ikara. Pathan, likhan, nrutyan. What we are getting from that is the pulling shabda prathama vibhakti. So please don't confuse when I using a striling shabda from that. It will not be pathani. It will be pathanti. Okay. So that is why I am trying to get you to the pratipadikam rupam. एकवारं कोऽपि पश्यन् पठतु कृपया. रीटा भगिनी, रीटा भगिनी, अन्यथा सा मां ताडयति यत् मह्यं न ददाति. शत्रु लटि शत्रु पठन्ति पठत् सन्ति सत् लिखन्ति लिखत् घ्नन्ति घ्नत्. उत्तमं, धन्यवादः. प्रेरणा भगिनी.
नृत्यन्ति नृत्यात्, ददति ददत्, चोरयन्ति चोरयत्, भवन्ति भवत्। उत्तमं, धन्यवादः। संपत् कुमार महोदय, भागं वोढुम् इच्छति वा? अस्तु महोदय। वदतु। कुर्वन्ति कुर्वत्, क्रीणन्ति क्रीणत्, क्षिपन्ति क्षिपत्, ब्रुवन्ति ब्रुवत्। उत्तमम्। इदानीं सर्वे रूपाणि अवगच्छन्ति इति मन्ये। अत्र वयम् लघु अभ्यासं कुर्मः। यथा मया अत्र लिखितं, पतति इति लट् लकार प्रथम पुरुष एकवचन रूपम् अस्ति। तत्र पतन्ति इति बहुवचन रूपम् अस्ति। तस्मात् वयं पतन् इति पुल्लिङ्ग शब्द वयं कुर्मः। पतन्। अस्तु, यथा मया अत्र दर्शितं, पतति पतन्ति, तस्मात् पतन् इति वयं पुल्लिङ्ग शब्द प्राप्नुमः, शत्रुप्रत्ययान्तम्। इदानीं दीपक महोदय, क्रीडति, अत्र वदतु। क्रीडति रूपं किं भवति? क्रीडन्ति क्रीडन्। दीपक महोदय कः अस्ति? न, क्षम्यतां महोदय। you have to place both the forms, bahuvachana form of lat lakar as well as the kshatru pratyanta of pullinga. क्रीडन्ति क्रीडन्। उत्तमं। क्रीडन्ति क्रीडन्। उत्तमं। शोभा भगिनी, नमति नमति नमन्ति नमन्। उत्तमं। भवानी भगिनी, स्मरति अस्तु। मेघना भगिनी, स्मरति स्मरति स्मरन्ति। स्मरति इति प्रातिपदिक अस्ति, अने शत्रुप्रत्यय स्मरन् इति भवति। मया काम् आहूतवान्। मेघना भगिनी। आम् आम् वदामि। अस्तु, वदतु। एतादृशं तद्वदेव वदामि, कृपया तेषां वीडियो उद्घाटयतु। अहं न आह्वयितुं शक्नोमि। न दृश्यते वा? न जानामि, दृश्यते न वा? इदानीं वदतु। दृश्यते। स्मरति स्मरन्ति स्मरन्। उत्तमम् उत्तमं। धन्यवादः। कामिनी भगिनी, स्वागतं। कुप्यति। नमो नमः। नमो नमः। कुप्यन्ति कुप्यन्। उत्तमम्। अनु भगिनी, दण्डयति। दण्डयन्ति दण्डयन्। दण्डयन्। उत्तमम्। इदानीं रूपाणि कथं भवति इति किञ्चित् अवगन्तुं शक्नुवन्ति इति मन्ये। अत्र रूपाणि पश्यन्तु। सीमा भगिनी, भवत् जैसे भवान् भवन्तौ भवन्तः। अत्र भवान् न भवति खलु, अत्र भवन् इति शब्दः अस्ति, आकार न भवति। अत्र एतदेव रूपम् अस्ति, अन्यत्र कोऽपि परिवर्तनं न भवति। प्रथमा विभक्ति एकवचने किञ्चित् परिवर्तनं भवति, अन्यथा भवत् शब्दवत् एव चलति। बहुवचनं कृत्वा ति निष्कासयामः। इदानीं उत्तराणि पश्यन्तु। कोऽपि वदतु। भुवनेश्वरी भगिनी, पठतु कृपया। आं महोदय। पठति पठन्ति पठन्, क्रीडति क्रीडन्ति क्रीडन्। उत्तमं, धन्यवादः। इदानीं नमन्। सीमा भगिनी वदतु। स्मरति स्मरन्ति स्मरन्, कुप्यति कुप्यन्ति कुप्यन्, दण्डयति दण्डयन्ति दण्डयन्। उत्तमम् उत्तमं, धन्यवादः। इदानीं वयं वाक्ये प्रयोगः कथं कुर्मः? शिशुः धावति, यथा पूर्वमुक्तं क्रियाद्वयं भवति समानसमये। अस्तु, अत्र शिशुः धावति पतति। तर्हि शिशुः धावन् पतति। अत्र धावति पतति। अत्र पश्यतु,
कर्ता एकमेव अस्ति, शिशुः एव कर्ता। शिशुः धावति, शिशुः पतति, शिशुः धावन् पतति। अस्तु, कथं प्रयोगः अत्र वर्तते? अत्र धावन् इति शिशोः विशेषण प्रयोगः क्रियते। कीदृशः शिशुः पठति? धावन् शिशुः पठति। So when we are doing an anvayah, so you have to keep in mind कीदृशः शिशुः पतति, धावन् शिशुः पठति। Right? सुहास महोदय, द्वितीयं वाक्यं कृपया पठतु। अनुजः आगच्छति वदति, अनुजः आगच्छन् वदति। उत्तमम्। अनुजः आगच्छन् वदति, अनुजः आगच्छति, अनुजः वदति, अनुजः आगच्छन् वदति। कीदृशः अनुजः वदति? आगच्छन् अनुजः वदति। अस्तु, नमो नमः महोदय। नमो नमः। प्रश्नः जायते। वदतु। शिशुः धावन् पतति, अत्र धावन् कीदृशः शिशुः अस्ति चेत् विशेषणं विशेषणत्वेन प्रयोगः अस्ति। अत्र शत्रुशानच् प्रत्ययोः विशेषण विशेषयोः भावः अस्ति। सप्तषु विभक्तिषु, सप्तषु त्रिषु लिङ्गेषु, त्रिषु वचनेषु भवति। अहम् अग्रे पाठयामि, चिन्ता मास्तु। अत्र इदानीं सुजाता महोदय, कृपया चतुर्थं वाक्यं। श्रीनिवासः गायति नृत्यति, श्रीनिवासः गायन् नृत्यति। कीदृश श्रीनिवासः नृत्यति? गायन् श्रीनिवासः नृत्यति। उत्तमम्, उत्तमम्। भुवनेश्वरी भगिनी, कृष्णः कृष्णः चोरयति चिन्तयति, कृष्णः चोरयन् चिन्तयति। अन्वयः करोतु। कृष्णः चोरयन् कृष्णः चिन्तयति। कीदृशः कृष्णः चिन्तयति? इदानीं चोरयन् कृष्णः चिन्तयति। सो कर्तुः विशेषणस्य प्रयोगः भवति। इदानीं आह्वयामि। अन्नपूर्णा भगिनी वदति वा? शिक्षकः पाठयति लिखति, शिक्षकः पाठयन् लिखति। उत्तमम्। अन्वयः? कीदृशः शिक्षकः भवती अन्नपूर्णा भगिनी वदति खलु? कीदृशः शिक्षकः लिखति, पाठयन् शिक्षकः लिखति। उत्तमं, धन्यवादः। दक्षा भगिनी, राघवः? सम्यक्तया न दृश्यते। राघवः राघवः जिघ्नति तुष्यति, राघवः जिघ्नन् तुष्यति, जिघ्रन् तुष्यति, जिघ्रन् राघवः तुष्यति। उत्तमम्। राघवः जिघ्रति, राघवः तुष्यति, राघवः जिघ्रन् तुष्यति। सो क्रियाद्वयं समानकाले भवति। अस्तु, तस्मात् वयं शत्रु वा शानच् प्रत्ययस्य प्रयोगं कुर्मः। अत्र अस्माभिः द्रष्टव्यम्, अस्माकं मनसि प्रश्नः स्युः यत् कृदन्तानां विषये प्रेजेंट कंटिन्यूअस अस्ति इति सर्वे वदन्ति। संस्कृतभाषायां प्रेजेंट कंटिन्यूअस नास्ति, एकमेव वर्तमानकालः अस्ति। बालकः गच्छति, बालकः गच्छन् अस्ति, अनयोः कोऽपि भेदः नास्ति। So this balak is going or balak goes is the same thing. संस्कृत भाषायां अनयोः भेदः न क्रियते. So generally what we are said, the Shatru Pratyaya is used only in the present continuous tense, but it is not that. It is just a method of expressing the Vartaman Kal. Gacchannasti and Gacchati.
but there is an advantage of using gachan asti because we can use that in a all 7 vibhaktis, all 3 vachanas. Right? We will come gradually. Okay. Raghavah chikhrati tushyati. Idanim kopi vadati va? Antimam vakyam. अहं वदामि अहं वदामि। तेजल भगिनी वदतु कृपया। रजकः क्षालयति पश्यति। रजकः क्षालयन् पश्यति। कीदृशः रजकः पश्यति? क्षालयन् रजकः पश्यति। उत्तमम् उत्तमम्। भ्राता अत्र एकः प्रश्नः अस्ति। यदा प्रथम वाक्ये शिशुः धावति, यदा धावन् अस्ति तदा कथं पतितुं शक्नोति? यदा पतति तदा धावितुं न शक्नोति। न, धावन समये पतति। धावन यानी दौड़ना। हाँ। Now, what she wants to ask is if the balaka is fell down, so at that time the dhavan kriya is stopped. But what I wanted to say is, so he was running and fell at the same down. And fell down. He fell down while running. Okay. But if you want to say twa pratyaya, one more question. Yes, sir. Rajakah क्षालयन् पश्यति, मतलब वॉशरमैन धोते धोते देखता है, ऐसा उसका धोते धोते यहाँ देखता है, इतस्ततः पश्यति। तत्र तु भवितुम् अर्हति, यदि वस्त्रप्रक्षालनं करोति तदा अत्र तत्र द्रष्टुं शक्नोति, परन्तु यदा एकवारं पतति तदा न धावति। अनन्तरं धावति न, धावन् समये पतितुं शक्नोति खलु। अत्र धावति इति क्रियापदेन सह अयं प्रत्ययः, पतति क्रियापदेन सह अयं प्रत्ययः न भवति। So when he is fall down, he cannot again continue that kriya. So while he was running, he fell down. In English also we say the same thing, I think. एकवारम् अहं वदामि, यदा बालकः छात्रस्य नाम अस्ति रामः, रामः पतति, कदा पतति? धावन् समये पतति इति सम्यक् अस्ति। तत्तु सत्यमेव, परन्तु मम प्रश्नः भिन्नरीत्या, सामान्यरीत्या क्रियाद्वयं समानसमये भवन्ति इति भवन्तः शक्यते न? अस्तु महोदय, धन्यवादः। अहं चिन्तयामि दौड़ता हुआ बालक या दौड़ता हुआ शिशु गिरता है। नहीं, same, that is the exact meaning of the word sentence, but normally it is said that in Shatru Pratyay 2 kriyas happen simultaneously. So here, not happening. So but it doesn't mean that one kriya is happening and other kriya cannot happen at the same time. The second kriya is, so we are not using the Shatru Pratyay in the patati, because once he fell down, the patan kriya is stopped. Yes. So we are not showing the Shishu Dhavan Patan Gachati. We cannot say that. Mahodaya, can we ask Tejal Bhagini, vadanti prichhati? Vadanti prichhati. शक्यते वा? शक्यते। उच्चैः वदन्ति पृच्छति। वदन्ति में ती दीर्घ वो दीर्घ नदी शब्दवत प्रचलन। और ये सर ऐसा भी होता है ना कि क्षालयन् पश्यति, मतलब वो देखती ही नहीं रहती है, एक क्रिया चालू है तो वो ही नहीं करती, दूसरा धोने की क्रिया भी चालू है और देखने की क्रिया भी चालू है। क्योंकि कोई क्रिया ऐसी होती है जहां पर 2 क्रिया एक साथ, जैसे पतति है,
वो पतन की क्रिया बार बार नहीं होती, एक ही बार हो गई, हाँ वो ही, वो हाँ। बार बार नहीं गिरता है, एक ही बार गिरता है, लेकिन दौड़ता कंटिन्यूअस है। जब तो दौड़ रहा था तब वो गिर नहीं रहा था, जब माने एक बार गिर गया तो वो क्रिया स्टॉप हो गई। ठीक है ना, तो इसलिए हम लोग पतति में शत्रु प्रत्यय नहीं लगाया है, हम लोग ने धावती है में शत्रु प्रत्यय लगाया है। अस्तु, अग्रे गच्छामः। रूपाणि कथं भवति, त्रिषु लिंगेषु भवति। अत्र तकारान्त पुल्लिंग शब्द कथं भवति, पठन् पठन्तौ पठन्तः, तकारान्त भवत् शब्दवत् चलति। एकमेव अत्र भेदः, अत्र भवत् शब्द प्रथमा विभक्तौ भवान् इति भवति, परन्तु अत्र पठन् एव पठ्यते। गच्छन् गच्छन्तौ गच्छन्तः, स्मरन् स्मरन्तौ स्मरन्तः, क्रीडन् क्रीडन्तौ क्रीडन्तः, हसन् हसन्तौ हसन्तः। अस्तु, अवगच्छन्ति वा? रूपाणि कथं भवति, पुल्लिंग शब्द पठन् रामः गच्छति, अथवा रामः पठन् गच्छति, अथवा पठन् रामः गच्छति। अत्र पठन् इति रामस्य विशेषणं भवति, पठन् रामः गच्छति। अत्र वयं अस्य पदस्य सप्तसु विभक्तिषु त्रिषु वचनेषु अपि वयं वक्तुं शक्नुमः। पठन्तं रामं माता आह्वयति, पठन्तं रामं माता आह्वयति। कीदृशं रामं माता आह्वयति, पठन्तं रामः, पठनस्य क्रिया चलति तदानीम् एव, परन्तु तस्मिन् समये एव तस्य माता तम् आह्वयति, पठन्तं रामं माता आह्वयति। पठता रामेण पुस्तकं ददातु, वा पठता रामेण पुस्तकं ददातु, न पठता न दीयते, पुस्तकं दीयते। पठता रामेण, तत्र शत्रुप्रत्ययस्य प्रयोगं कुर्मः, पठता न तु कर्मणि। रामेण सह गच्छति। पठता रामेण सह सीता गच्छति, अत्र कीदृश रामेण सह गच्छति, पठता रामेण सह। अस्तु, अत्र बालकः पठन् लिखति, अत्र पश्यतु एकमेव अत्र कृदन्त शब्दः अस्ति, अत्र पुरुषः भेद न भवति, प्रथम पुरुष उत्तम पुरुष मध्यम पुरुष, अत्र पुरुषः भेद नास्ति, परन्तु लिंग भेद अस्ति, पुल्लिंग शब्द स्त्रीलिंग शब्द, परन्तु लकारे पुरुष भेद अस्ति, लिंग भेद नास्ति। बालकः पठन् लिखति, बालिका अस्ति चेत् बालिका पठन्ति लिखति, अत्र लिखति समानमेव भवति रूपं, परन्तु पठन्ति इति भवति। अत्र द्विवचने छात्रौ पठन्तौ लिखतः, छात्रौ द्विवचने अस्ति, अत्र लिखतः भवति, अत्र पठन् शब्दस्य द्विवचनं प्रथमा विभक्तौ, पठन्तौ छात्रौ लिखतः। कीदृशौ छात्रौ लिखतः, पठन्तौ छात्रौ लिखतः। वयं पठन्तः लिखामः, वयं पठन्तः लिखामः, वयं लिखामः। कीदृशं वयं, वयं पठन्तं लिखामः। अवगच्छन्ति वा? एतावत् पर्यन्तं कोऽपि संशयः अस्ति वा? न, आम् न महोदय। आम् आम्। पठते रामाय फलं ददातु। अत्र पठते रामाय फलं ददातु इति भवति, अर्हति।
एकनिमिषम्। अत्र अभ्यासः सर्वे द्रष्टुं शक्नुवन्ति वा? पठते रामाय खलु? आं महोदय। पठते द्वितीया चतुर्थी विभक्ति। पठ रामाय भवितुं हाँ शक्यते। हाँ, पठते रामाय पुस्तकं ददातु। पाठयतः गुरोः ज्ञानं स्वीकरोतु। अस्तु, अत्र पश्यन्तु, व्याघ्राः हरिणं पश्यन्ति, शीघ्रं धावन्ति। अत्र क्रियापदद्वयं, पश्यति, धावति। कथं भवति? व्याघ्राः हरिणं पश्यति, हरिणं पश्यन्तः ते धावन्ति। अस्तु, व्याघ्राः हरिणं पश्यन्ति, शीघ्रं धावन्ति। यस्मिन् समये ते हरिणं पश्यन्ति ते धावन्ति। तो पश्यन्तः एंड धावन्ति। एक वयं पश्यन्तः इति शत्रुप्रत्ययान्तरूपम् एंड धावन्ति इति लकाररूपम्। इदानीम् अर्चकाः मन्त्रं वदन्ति, अर्चनां कुर्वन्ति। अर्चकाः मन्त्रं वदन्ति, अर्चनां कुर्वन्ति। अत्र वदन्ति, कुर्वन्ति। अर्चकाः वदतु। अर्चकाः मन्त्रं वदन्तः अर्चनां कुर्वन्ति। उत्तमम्। यथा लिखितमस्ति, द्रष्टव्यं न द्रष्टव्यम्, अहं स्टाप् शेर् करोमि। अस्तु, अहमेव इदानीं पश्यामि। अस्तु, अहं वक्ष्यामि केवलं। धीवराः, ध्यानेन शृण्वन्तु, धीवराः जालं प्रसारयन्ति, गीतं गायन्ति। ध्यानेन शृण्वन्तु, धीवराः फिशर्मेन् जालं प्रसारयन्ति, गीतं गायन्ति। सुहास महोदय। धीवराः जालं प्रसारयन्तः गानं गायन्ति। उत्तम, गीतं गायन्ति। उत्तमं, गीतं गायन्ति। हाँ, सीमा भगिनी। बालकाः आसन्दे उपविशन्ति, पुस्तकं स्वीकुर्वन्ति। बालकाः आसन्दम् उपविशन्ति, पुस्तकं स्वीकुर्वन्ति। अन्य कोऽपि मा वदतु कृपया। सीमा भगिनी। बालकाः आसन्दम् आसन्दे उपविशन्तः पुस्तकं स्वीकुर्वन्ति। पुनः एकवारं वदतु। बालकाः आसन्दे उपविशन्तः पुस्तकं स्वीकुर्वन्ति। अत्र अस्माभिः अवधातव्यं, बालकाः इति न वक्तव्यं, बालकाः। बालकाः नास्ति, हलन्त शब्द लकार हलन्त नास्ति। अत्र बालकाः आसन्दे उपविशन्ति, पुस्तकं स्वीकुर्वन्ति। धन्यवादः। तरुणाः धनं सम्पादयन्ति, आनन्दम् अनुभवन्ति। रक्षा भगिनी। तरुणाः धनं सम्पादयन्ति, आनन्दम् अनुभवन्ति। तरुणः धनं सम्पादयन्तः आनन्दम् पुनः एकवारं वदतु। रक्षा भगिनी, पुनः एकवारं वदतु। तरुणाः धनं सम्पादयन्तः
आनन्दं कुर्वन्ति अनुभवन्ति उत्तमम् अनुभवन्ति अनुभवन्ति इदानीं दीपक महोदय भवान् विवक्षति वा आम् अध्यापकाः पाठं बोधयन्ति प्रश्नं पृच्छन्ति अध्यापकः पाठं बोधयन्ति प्रश्नं पृच्छन्ति अध्यापकः पाठं बोधयन्तः प्रश्नः पृच्छति अध्यापकाः भवानी माता मा न न वदतु न अध्यापकाः पाठं बोधयन्ति अध्यापकाः पाठं बोधयन्तः प्रश्नः पृच्छन्ति प्रश्नः स्यात् वा प्रश्नः पृच्छन्ति प्रश्नः स्यात् वा का विभक्ति भवेत् तत्र पृच्छन्ति प्रश्नः पृच्छन्ति प्रश्नः स्यात् वा प्रश्नः पृच्छन्ति पुनः एकवारम् अध्यापकाः पाठयं बोधयन्तः प्रश्नः पृच्छन्ति प्रश्नं पृच्छन्ति प्रश्नं पृच्छन्ति क्षम्यताम् इत्यदा मया उक्तं का विभक्ति भवेत् तत्र विद्वान् भवति पृच्छन् विद्वान् भवति अत्र पुनः अस्य प्रयोगः बहु उत्तमं वर्तते द्रष्टुं शक्नुवन्ति वा आं महोदय मया सम्पूर्णं न लिखितं कानिचन PDF माध्यमेन पाठयामि तत्र पश्यन्तु two sentences the karta if the same so how it can be reused katham asya prayogah vartate ramah pathati ramam mata pashyati so vayam kim kurmah atra vakyadvayam vayam ekam vakyam tasmat kurmah तर्हि कथं भवति एकमेव वाक्यं पदेन सह वयं शत्रुप्रत्ययस्य योजनं कुर्मः अत्र रामं माता पश्यति रामः पठति अत्र रामः इति पदं प्रथमा विभक्तौ अस्ति अत्र रामः इति पदं द्वितीया विभक्तौ अस्ति तर्हि कीदृशं वयं वक्तुं शक्नुमः पठन्तं रामं माता पश्यति पठन्तं रामं माता pashyati. So if we write this way, we are combining two sentences. Ramah patati, Ramah gacchati iti nasti. Atra pashyatu, there is a difference. The karta here, one in the first thing, it is in prathama vibhakti, is a karta. And in the second sentence, it is in karma. So mata is a karta here. Astu? Kidrisham Ramam pashyati, pathantam Ramam mata pashyati. So in this way we can combine two sentences. Atra pashyatu Devadattaha pachati, Devadattaha vadati. Atra saptasu vibhaktisu ayam asya prayogaha katham vartate. Atra dhyanena pashyantu Devadattaha pachati, Devadattaha vadati. Pachan Devadattaha. Devadatta kidrishaha Devadattaha vadati. Pachan Devadattaha vadati. So which sort of a Devadatta is speaking? The Devadatta who is cooking, that person is speaking at the same time. Pachan Devadattaha vadati. So prathama vibhaktau ayam vakyam, idam vakyam. Idanim dvitiya vibhaktau katham prayogam kurmaha. Devadattaha pachati tam mata pashyati. Pachantam Devadattam mata pashyati. Atra mata iti karta. Drash dhatoho karta mata atra. Mata pashyati. Kam pashyati mata Devadattam pashyati. Kidrisham Devadattam mata pashyati.
पचन्तं देवदत्तं माता पश्यति। अन्वयः सदा वयं कुर्मः चेत् अस्माकं सम्यक् रूपेण अवगन्तुं वयं शक्नुमः। सर्वदा अन्वयं करणीयम्। अस्तु। देवदत्तः पचति तेन सह माता तिष्ठति। प्रथमं एव पचनं करोति स्यात्, अतः देवदत्तः पचति तेन सह माता तिष्ठति। पचता देवदत्तेन सह माता तिष्ठति। अत्र पश्यतु, तिष्ठति इति क्रियायाः कर्ता अपि माता अस्ति, परन्तु केन सह इति अस्ति चेत् देवदत्तेन सह माता तिष्ठति। कीदृशेन देवदत्तेन सह? पचता देवदत्तेन सह माता तिष्ठति। भवत् शब्द भवत् स्वरूपं मनसि स्थापयन्तु। भवता, भवते, भवतः, भवतः, भवति, हे भवन्। अस्तु। देवदत्तः पचति, तस्मै माता स्थालिकां ददाति। तस्मै माता स्थालिकां ददाति। अत्र सर्वत्र द्वितीय वाक्ये माता इति कर्ता। सर्वासु सर्वाणां क्रियाणां कर्ता माता एव अस्ति। इदानीं पचते देवदत्ताय माता स्थालिकां ददाति। माता स्थालिकां ददाति। माता आदौ किं ददाति? स्थालिकां ददाति वा कां ददाति? स्थालिकां ददाति। कस्मै ददाति? माता देवदत्ताय ददाति। अत्र कीदृशाय देवदत्ताय? पचते देवदत्ताय माता स्थालिकां ददाति। आत्मनि प्रत्यय आत्मनिपदी न आत्मनिपदी नास्ति, कृदन्त अस्ति। भवत् शब्द किम् अस्ति? भवत् शब्द मनसि स्थापयतु। भवते, भवतः, भवतः, भवति। इदानीं पंचमा विभक्ति। देवदत्तः पचति, तस्मात् माता चमसं स्वीकरोति। अत्रापि माता क्रिया कर्ता अस्ति। पचतः देवदत्तात् माता चमसं स्वीकरोति। माता स्वीकरोति। किं स्वीकरोति? चमसं स्वीकरोति। कस्मात् स्वीकरोति? देवदत्तात् स्वीकरोति। कीदृशात्? देवदत्तात्। पचतः देवदत्तात् माता चमसं स्वीकरोति। सर्वे अवगन्तुं शक्नुवन्ति वा? कुत्रापि संशयः नास्ति इति मन्ये। आम् आम् महोदय, क्षम्यताम्, अहं बहिः गच्छामि। गन्तुं शक्नोति। अस्तु, धन्यवादः। देवदत्तः पचति, तस्य महान् उत्साहः। देवदत्तः पचति, तस्य महान् उत्साहः। अत्र देवदत्तस्य समानमेव। देवदत्तः पचति, देवदत्तस्य महान् उत्साहः भवति। पचतः देवदत्तस्य महान् उत्साहः वयं भवति वा अस्ति इति अध्याहार कर्तव्यं। वयं स्वीकर्तुं शक्नुमः। पचतः देवदत्तस्य महान् उत्साहः। देवदत्तः पचति, तस्य महान् उत्साहः। पचतः देवदत्तस्य महान् उत्साहः। इदानीं सप्तमी विभक्ति। देवदत्तः पचति, तस्मिन् माता स्निह्यति। पचति देवदत्ते माता स्निह्यति। पचति देवदत्ते माता स्निह्यति। देवदत्तः पचति, हे देवदत्त, किं तव हस्ते इति सर्वे आह्वयति। अस्तु। इति हे पचन् देवदत्त, किं तव हस्ते इति। पचन् अत्र संबोधन विभक्ति भवति। यथा संबोधन क्रियते चेत् हे देवदत्त, तव हस्ते किमस्ति इति। हे देवदत्त, कीदृश देवदत्त? पचति देवदत्त। हे पचन् देवदत्त, किं तव हस्ते? अस्तु। Two completely different independent sentences.
अतः वयं सत्सप्तम्याः प्रयोगं पश्यामः। अस्माभिः पूर्वं पठितं या सति इति यदा तदा इति कुत्रापि भवति, यदा आगच्छति यदा वदति तस्मिन् समये वयं सत्सप्तम्याः प्रयोगं कर्तुं शक्नुमः। यदा देवदत्तः श्लोकं वदति तदा कृष्णः आगच्छति। यदा देवदत्तः श्लोकः वदति तदा कृष्णः आगच्छति। अत्र देवदत्ते श्लोकं वदति सति कृष्णः आगच्छति। सति इति अध्यार्तव्यं। You can write or you may not write, but this is sati is just to remember that this is a sat saptami prayoga. This is we have taken as an adhyar. So in a क्षम्यताम सती औस धातु का शत्रु पद का सप्तमी है। हाँ, औस धातु का अच्छा हाँ, आप थोड़ा लेट से ज्वाइन किया है, मैंने पहले ही बताया था, ये हम लोग अभ्यास किए हुए हैं। देवदत्ते श्लोकम वदति सति कृष्णः आगच्छति। सो यदा देवदत्तः श्लोकं वदति तदा कृष्णः आगच्छति। अत्र देवदत्तः प्रथमा विभक्तौ अस्ति। अत्र सत्सप्तम्यां देवदत्तः कर्ता अस्ति, सप्तम्यां स्यात्। So it has to be in saptami vibhakti, and the krudanta which follows the devadatta will also be in the saptami vibhakti. Devadatte shlokam vadati sati krishnaha agacchati. यदा स्त्रीलिंगे अस्ति चेत् यदा सीता ग्रंथं पठति तदा आचार्य शृणोति। सीतायां ग्रंथं पठन्त्यां सत्यां आचार्य शृणोति। सीतायां पठन्त्याम् अथा अस्माभिः पूर्वं दृष्टं विशेषण विशेषयोः भावः भवति। अत्र सीतायां सप्तमी अस्ति चेत् अत्रापि सप्तमी भवेत्। पठन्त्यां सीतायां ग्रंथम् आचार्यः शृणोति। अस्तु। अत्र अस्माभिः पूर्वमेव दृष्टं स्युत् कथं भवति रूपाणि। पुल्लिंग शब्द अस्माभिः पूर्वं दृष्टं। स्त्रीलिंग शब्द वयम् अग्रिमे वर्गे कुर्मः खलु। शत्रुप्रत्यय अत्र तु भविष्यत्काले एव दर्शितम् अस्ति। अत्र कोऽपि संशयः अस्ति वा? स्त्रीलिङ्गरूप नदीवत् चलति किम्? स्त्रीलिङ्गरूप नदीवत् चलति। वयम् आगमिष्यामः। अग्रिमे सप्ताहे वयं पठनं कुर्मः। अद्य कर्तुम् इच्छति वा? समयः अस्ति चेत् अद्य अपि कारयिष्यामि। समय नास्ति। मनसि स्थापयतु किं करोमि। तर्हि अग्रिमे रविवासरे कुर्मः खलु। तर्हि सामान्यरूपेण किं भवति, तत्र दीर्घ इकारान्त शब्दाः भवन्ति। यदा पठन् इति अस्ति तर्हि पठन्ति इति शब्दः भवति। पठन्ति, पठन्त्यौ, पठन्त्यः इति रूपाणि भवन्ति प्रथमा विभक्तौ। लिखन्ति, लिखन्त्यौ, लिखन्त्यः। अस्तु। ईकार दीर्घ इकारान्त शब्दः भवति। नदी शब्दवत् रूपाणि चलन्ति। परन्तु केषुचित् धातुषु तस्य स्त्रीलिङ्ग शब्दानां परिवर्तनं भवति। यथा करोति इति अस्ति। करोति कुर्वति। तत्र शिक्षकः कः? क्षम्यताम्।
sorry, क्षम्यताम्. See, in this way, I lost what I was trying to tell. I just forgot. The continuity. Continuity. So, तद्वत् एव भवति यथा भगिन्या उक्तं. कुर्वति भवति. सामान्य रूपेण किं भवति, अस्माभिः किं करणीयं? न पठन्ति इति शब्द सामान्य रूपेण स्त्री शब्द कथं करणीयम्? अत्र नकारस्य आगमः कुत्र भवति, कुत्र न भवति? अहम् एवमेव वदामि, मया किमपि न लिखितमस्ति. ध्यानेन शृण्वन्तु. यथा पठति इति वयं लट् लकारस्य प्रथम पुरुषस्य वचनं स्वीकुर्मः. पठति. अस्य आनुपूर्विक कथं करणीयं? प अ ठ अ ति. अस्तु. तत्र ति इति प्रत्यय अस्ति, तस्मात् पूर्वं किम् अस्ति? ठकारस्य अकार अस्ति. अस्तु. यथा अकार अस्ति चेत् तत्र नुमागम भवति. तत्र नुमागम भवति. नुमागम इत्युक्ते नकारस्य आगमः भवति. अत्र पठन्, अत्र पठन् इति पुल्लिंग शब्द भवति, परन्तु पठन्ति इति स्त्रीलिंग शब्द भवति. पठन्ति इति प्रातिपदिकम् एव भवति. इदानीं पठन्ति शब्दस्य रूपाणि प्रचलन्ति नदी शब्दवत्. अत्र लिखन्ति इति लिखति इति लट् लकारे प्रथम पुरुष एकवचन लिखति. ति तस्मात् पूर्वम् अकार विद्यमान अस्ति चेत् पठन्ति लिखन्ति नकार श्रूयते. नकारस्य आगमः भवति. परन्तु करोति, अत्र करोति कुरुतः कुर्वन्ति इति रूपाणि. अत्र ओकार विद्यते, अतः नकारस्य आगमः न भवति. तर्हि करोति कुर्वति. अस्तु. इदानीम् अन्य कोऽपि मनसि अस्ति वा? शृणोति. ददाति. ददाति ददति एव भवति. ददन्ति. ददाति इति आकार अस्ति न भवति. आकार अस्ति तर्हि न भवति. ददति एव. शक्नोति. ओकार अस्ति, शृणोति एव. ओकार अस्ति चेत् तर्हि सर्वत्र नकारस्य आगमः न भवति. केवलं ह्रस्व आकार अस्ति चेदेव भवति. नुमागमः भवति. नुमागमः भवति अथवा नकारस्य आगमः भवति. इदा भगिनी, इदानीं भवानी भगिनी पाणिनी पठन्ति खलु, तर्हि नकारस्य आगमः नुमागम इति झटिति अवगच्छति. न महोदय, इदानीमेव पुनस्मरणं करोमि. बहुवारम् अहं त्यक्तवती वर्गं. पुनः करपत्रं दृष्ट्वा ध्वनिमुद्रणं श्रुत्वा एव बहु उत्तमं करोति. कार्यं बहु उत्तमम्. अस्माभिः निश्चयेन पाणिनि व्याकरणं पठितव्यम्. अत्र आगमः भवन्ति खलु, कित् आगमः भवति, मित् आगमः भवति. स्वयं पठितुं समये क्लेशः भवति, सन्देहः बहवः भवन्ति. भवेयुः, चिन्ता मास्तु. गणे प्रश्नः पृच्छन्तु. इदानीं वर्गे वक्तुं समये तु सन्देहस्य निवारणं भवति. धन्यवादः. आगमः अस्ति चेत् अत्र आगमः द्विधा भवति. मुखागम कित् टित् इति आगमः भवति. यच्च अन्त्रे टकार विद्यते टित् इति आगमः भवति. ककार अस्ति चेत् कित् आगमः भवति.
आद्यन्तौ टकितौ अनेन सूत्रेण टिक् कितौ इति आगमः इति नकारः आगमः भवति वा मकारस्य आगमः भवति, परन्तु कुत्र वयं स्थापयामः, अयं वर्णः वयं कुत्र स्थापयामः, वयं जानीमः यत् पकारस्य आगमः भवति वा नकारस्य आगमः भवति, परन्तु वयं कुत्र स्थापयामः। अत्र आद्यन्तौ टकितौ इति टिक् प्रत्ययः टिक् अस्ति चेत् आदौ भवति, कित् अस्ति चेत् अनन्तरं भवति। हाँ, तर्हि किमपि यत्र ककारस्य लोपः, हाँ अहं न अवगतवती। किमपि अस्ति चेत् भवती न अवगच्छति इदानीं। पाणिनीयव्याकरणे ये सर्वाणि आगच्छन्ति तदेव अध्यापकः उच्यते। अत्र बहूनि सूत्राणि सन्ति। अत्र एकनिमिषं मया किञ्चित् निर्मीयते पुनः पूर्वं यदा ज्ञातुम् इच्छति चेत् अहं शेर् करोमि। दृश्यते वा? आं महोदय, इदानीम् अत्र आगमः पाणिनिव्याकरणे त्रिधा भवति, टित् कित् मित्. So there is a reason for using tit, kit and mit, because there are all each sangyakaha, and there is called tit agamaha, kit agamaha, mit agamaha. Tra sudagam bhavati, sakarasya agama bhavati chet sut agamah, sudagamah. Sa adhikam ut agamah, sut agamah. Atya takarasya it sangya bhavati, tari tit iti bhavati. आद्यन्तौ टकितौ अत्र सकार पूर्वम् एव अवशिष्यते, स्थाप्यते। नुमागम अत्र मकारस्य आगमः भवति, इति मकारस्य आगमचरि नकार अनन्तरं स्थाप्यते। तुगागम अस्ति क इति कित् आगति, आद्यन्तौ टकितौ कत् अनन्तरं भवति। अंत सूत्राणि पठन्तु। अति आद्यन्तौ टकितौ, आदि अन्तौ प्रथमा द्विवचनं, टकितौ प्रथमा द्विवचनं, टिक् कितौ। अट आगम भवति, तादृशमेव एडिशन ऑफ अकार। कुत्र अकार स्थापनीयः, मध्ये वा अन्ते वा, अतः एते सूत्रं वदति। आटस्य आगमः इति वयं वदामः, आटस्य आगमः तो टिक इति आगमः भवति। व्हेन वी से आट, तो अंतिम वर्ण विल बी टकार, तस्य इत संज्ञा भवति, and so this will be a tit agama, so it will be placed before the dhatu. So when we are doing a lang lakar and the dhatu is ajanta ajadi dhatu starting with a vowel, so this will have a akara in the before the dhatu. So tit dhatu saman rupena midachontyad paraha अंतिम अच्छस्य परः मित् आदेशः भवति। संस्कृत इति शब्दः पश्यतु, अत्र सुडागम भवति। लकारे भवति महोदय। किम? अट। हाँ, अट और आट दोनों लंग लकार में होता है। अट का आगम जब होता है इसीलिए हम लोग अट बोलते हैं और आट बोलते हैं। टकार क्यों बोलते हैं हम लोग? और भी कुछ बोल सकते हैं, क्योंकि जब टकार मतलब टीत हो जाते हैं, इत संज्ञा होती है, तो सर्वदा आगे में बैठाना पड़ता है। आदि तो यहाँ पर संस्कृत है, यहाँ पर संस्कृत में सकार का आगम होता है, तो उसको हम लोग सुटागम, सुट आगम, सुडागम बोलते हैं। तो वो सम के बाद में वो बैठता है। सुड आगम, आद्यंतो टकितो, आगम उसके कृ धातु के पहले बैठता है ये सकार।
सो आदि में बैठता है। तो सम स कृ प्लस त प्रत्यय संस्कृत। स प्रत्यय है ना, हाँ, त प्रत्यय, उसमें से ये वर्ड है। हाँ। संस्कृतम सम उपसर्गेण सह कृ धातु अस्ति, अत्र सुडागम भवति, सकारस्य आगम भवति। So the takara, when we are said it's a teeth, keeth, and myth, there is always a reason behind writing all these things. Otherwise, Panini wouldn't have written everything this, right? So when we are writing a teeth, keeth, and myth, so they are classifying a particular. This are into three times where it is placed. So adi in with the teeth will be placed just before. Kith will be placed after, and myth it is placed midachon tyat parah, antim achasya appare bhavati. Antim ach bhavati, atra pashyatu, numagam katra vidyate. Atra when we say kamp dhatu, atra kamp iti dhatu nasti. The मूल धातु किम अस्ति? कपि। कपि इति धातु अस्ति, अत्र इकारस्य इत् संज्ञा भवति। So the dhatu will be it, idit dhatu. So similarly, vand dhatu is a vadi it dhatu. Vadi. So this also idit dhatu. Oh. So then idito num dhato ho anena sutrena tasya numagam bhavati. Astu. अत्र नुमागम मकार, अत्र नुम मकारस्य इति संज्ञा भवति, मित् इति भवति। हाँ, मित् भवति, तत् कुत्र स्थापनीयः? अन्तिम अचस्य परे। अत्र क अ प इति अस्ति, तर्हि अकारस्य परे एकमेव हल स्वर अस्ति, ककारस्य परे अत्र स्थापनीयं, मकार वा नकार वा। अस्तु, तर्हि कं प इति भवति। अवगच्छन्ति? अत्र आवश्यकता नास्ति अस्मिन् स्तरे, परन्तु just because we had a discussion on this, so I just started. क्षम्यतां, मया अद्य वर्गस्य शीर्षकं शीर्षकस्य बहिः आगतवत्। हाँ, न शीर्षक न, मया अस्माकं विषयः समाप्तम् अभवत्। चतुर्षाणच् प्रत्ययः आसीत् खलु? न, समाप्तः अभवत्, परन्तु या केनापि भवत्या एव उक्तं यत् आगमः कथं भवति, अतः कामिनी भगिनी अपि उक्तवती नया मया न अवगतम्। मयापि न अवगतवती। अवगतवती न स्यात्, मया न अवगतम्। मया तृतीया विभक्ति कर्मणि वाच्य। मया न अवगतम्। मयापि। पुनः वक्ष्यामि वा? सर्वे अवगन्तुम् इच्छन्ति वा क्लेशः भवति? इदानीं मास्तु, क्लेशः भवति। अर्धहोरा भवति, अर्धहोरा भवति। यदा वक्तुम् इच्छति चेत् अर्धहोरा भवति। समयः अस्ति चेत् पाठयामि, चिन्ता मास्तु। अग्रिमे वर्गे पाठयन्तु। अग्रिमे वर्गे। अस्तु, चिन्ता मास्तु। For this they have to study that what are the